श्री शंकराचार्यकृतं श्री सुब्रह्मण्य भुजंग प्रयात स्तोत्रम्। सदा बालरूपापि विघ्नाद्रिहन्त्री महादन्ति वक्त्रापि पञ्चास्य मान्या विधीन्द्रादिमृग्या गणेशाभिधामे विधत्तां श्रियङ्कापि कल्याणमूर्तिः। सदा बालरूपापि विघ्नाद्रिहन्त्री महादन्ति वक्त्रापि पञ्चास्य मान्या विधीन्द्रादिमृग्या गणेशाभिधामे विधत्तां श्रियङ्कापि कल्याणमूर्तिः। न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यम्। चिदेकाषडास्या हृदि द्योतते मे मुखान्निस्सरन्ते गिरश्चापि चित्रम्। मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चित्तगेहम्। महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम्। यदा सन्निधानं गता मानवा मे भवाम्भोधिपारं गतास्ते तदैव। इति व्यञ्जयन् सिन्धुतीरे य आस्ते तमीडे पवित्रं पराशक्तिपुत्रम्। यथाब्धेस्तरङ्गालयं यान्ति तुङ्गास्तथैवापदः सन्निधौ सेवतां मे। इतीवोर्मिपङ्क्तिर्नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहन्तम्। गिरौ मन्निवासे सदा येऽधिरूढास्तदा पर्वते राजते तेऽधिरूढाः। इतीव ब्रुवन् गन्धशैलाधिरूढः सदेवो मुदे मे सदा षण्मुखोऽस्तु। महाम्भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तं भवार्तिं हरन्तं श्रयामो गुहन्तम्। महाम्भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तं भवार्तिं हरन्तं श्रयामो गुहन्तम्। लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसञ्छन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम्। प्रणद्धंसके मञ्जुलेत्यन्तशोणे मनोहारिलावण्यपीयूषपूर्णे मनःषट्पदो मे भवक्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे। सुवर्णाभदिव्याम्बरैर्भासमानां गणत्किङ्किणीमेखला शोभमानाम् लसद्धेमपट्टेन विद्योतमानां कटिं भावये स्कन्दते दीप्यमानाम्। पुलिन्देशकन्या भोगतुङ्गस्तनालिङ्गनासक्तकाश्मीररागम् नमस्याम्यहन्तारकारे तवोरस्वभक्तावने सर्वदा सानुरागम्। विधौ क्लुप्तदण्डान् स्वलीलाधृताण्डान् निरस्ते भषुण्डान् द्विषत्कालदण्डान् हतेन्द्रारिषण्डान् जगत्राणशौण्डान् सदा ते प्रचण्डान् श्रये बाहुदण्डान्। सदा शारदा षण्मृगाङ्कायति स्युः समुद्यन्त एव स्थिताश्चेत् समन्तात्। सदा पूर्णबिम्बाः कळङ्कैश्च हीनास्तदा त्वन्मुखानां ब्रुवे स्कन्दसाम्यम्। स्फुरन्मन्दहासैः सहंसानि चिञ्चत्कटाक्षावली भृङ्गसङ्घोज्ज्वलानि। सुधास्यन्ति बिम्बाधराणीशसूनो तवालोकये षण्मुखाम्भोरुहाणि। विशालेषु कर्णान्तदीर्घेष्वजस्रं दयास्यन्दिषु द्वादशस्वीक्षणेषु। मयीषत्कटाक्षः सकृत्पातितश्चेद्भवेत्ते दयाशीलकानामहानिः। सुताङ्गोद्भवो मेऽसि जीवेति षड्धा जपन्मन्त्रमीशो मुदा जिघ्रते यान्। जगद्भारभृद्भ्यो जगन्नाथ तेभ्यः किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः। स्फुरद्रत्नकेयूरहाराभिरामश्चलत्कुण्डलश्रीलसद्गण्डभागः। कटौ पीतवासाः करे चारुशक्तिः पुरस्तान्ममास्तां पुरारेस्तनूजः। इहायाहि वत्सेति हस्तान् प्रसार्याह्वयत्यादराच्छङ्करे मातुरङ्कात्। समुत्पत्यतातं श्रयन्तं कुमारं हराश्लिष्टगात्रं भजे बालमूर्तिम्। कुमारेशसूनो गुहस्कन्दसेनापते शक्तिपाणे मयूराधिरूढा। पुलिन्दात्मजाकान्तभक्तार्तिहारिन् प्रभो तारकारे सदा रक्ष मां त्वम्। प्रशान्तेन्द्रिये नष्टसंज्ञे विचेष्टे कफोद्गारिवक्त्रे भयोत्कम्पि गात्रे। प्रयाणोन्मुखे मय्यनाथे तदानीं द्रुतं मे दयाळो भवाग्रे गुहत्वम्। कृतान्तस्य दूतेषु चण्डेषु कोपाद्दहच्छिन्दि भिन्दीति मान्तर्जयत्सु। मयूरं समारुह्य माभैरिति त्वं पुरः शक्तिपाणिर्ममायाहि शीघ्रम्। प्रणम्या सकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारम्। न वक्तुं क्षमोऽहं तदानीं कृपाब्धे न कार्यान्तकाले मनागप्युपेक्षा। सहस्राण्डभोक्ता त्वया शूरनामाहतस्तारकः सिंहवक्त्रश्च दैत्यः। ममान्तर्हृदिस्थं मनः क्लेशमेकं न हंसि प्रभो किं करोमि क्वयामि। अहं सर्वदा दुःखभारावसन्नो भवान् दीनबन्धुस्त्वदन्यन्न याचे। भवद्भक्तिरोधं सदा क्लुप्तबाधं ममाधिद्रुतं नाशयो मासु तत्त्वम्। अपस्मारकुष्ठक्षयार्षः प्रमेहज्वरोन्मादगुल्मादिरोगा महान्तः। पिशाचाश्च सर्वे भवत्पत्रभूतिं विलोक्य क्षणात्तारकारे द्रवन्ते। दृशिस्कन्दमूर्तिश्रुतौ स्कन्दकीर्तिर्मुखे मे पवित्रं सदा तच्चरित्रम्। करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तुलीना ममाशेषभावाः। मुनीनामुताहो नृणां भक्तिभाजामभीष्टप्रदाः सन्ति सर्वत्र देवाः। नृणामन्त्यजानामपि स्वार्थदाने गुहाद्देवमन्यं न जाने न जाने। कळत्रं सुता बन्धुवर्गः पशुर्वा नरो वाथ नारी गृहे ये मदीयाः। यजन्तो नमन्तस्तुवन्तो भवन्तं स्मरन्तश्च ते सन्तु सर्वे कुमारा। मृगाः पक्षिणो दंशकाये च दुष्टास्तथा व्याधयो बाधकाये मदङ्गे। भवच्छक्तितीक्ष्णाग्रभिन्नाः सुदूरे विनश्यन्तु ते चूर्णितक्रौञ्चशैला। जनित्रै पिता च स्वपुत्रापराधं सहेतेन किं देवसेनाधिनाथा। अहं चातिबालो भवान् लोकतातः क्षमस्वापराधं समस्तं महेशा। जनित्रै पिता च स्वपुत्रापराधं सहेतेन किं देवसेनाधिनाथा। अहं चातिबालो भवान् लोकतातः क्षमस्वापराधं समस्तं महेशा। नमः केकिने शक्तये चापि तुभ्यं नमश्छागतुभ्यं नमः कुक्कुटाय। नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनस्कन्दमूर्ते नमस्ते नमोऽस्तु। नमः केकिने शक्तये चापि तुभ्यं नमश्छागतुभ्यं नमः कुक्कुटाय। नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनस्कन्दमूर्ते नमस्ते नमोऽस्तु। जयानन्दभूमं जयापारधामं जयामोघकीर्ते जयानन्दमूर्ते। जयानन्दसिन्धो जयाशेषबन्धो जयत्वं सदा मुक्तिदानेश सूनो। जयानन्दभूमं जयापारधामं जयामोघकीर्ते जयानन्दमूर्ते। जयानन्दसिन्धो जयाशेषबन्धो जयत्वं सदा मुक्तिदानेश सूनो। भुजङ्गाक्षवृत्तेन क्लुप्तं स्तवं यः पठेद्भक्तियुक्तो गुहं सम्प्रणम्य। सपुत्रान् कळत्रं धनं दीर्घमायुर्लभेत् स्कन्दसायुज्यमन्ते नरः सः।